ये देवाः देवा यज्ञहनः यज्ञहनो यज्ञमुषः यज्ञहन इति यज्ञाहनः यज्ञमुषः पृथिव्यां यज्ञमुष इति यज्ञामुषः पृथिव्यामधिध्यासते आसते इत्यासते अग्निर्मा महदेभ्यः देभ्यो रक्षतु रक्षतु गच्छेम गच्छेम सुकृतः सुकृतो वयं सुकृत इति सुकृतः वयमिति वयम् आगम्मा अगन्ममित्रावरुणा मित्रावरुणावरेण्या मित्रावरुणेति मित्रावरुणा वरेण्या रात्रीणां भागः भागो यवयोर्यः यो अस्ति अस्ति इत्यस्ति नागं गृह्णानाः सुकृतस्य लोके सुकृतस्येति सुकृतस्य लोके तृतीये पृष्ठे अधिरोचने दिवः दिव इति दिवः ये देवाः देवा यज्ञहनः यज्ञहनो यज्ञमुषः यज्ञहन इति यज्ञाहनः यज्ञमुषान्तरिक्षे यज्ञमुष इति यज्ञामुषः अन्तरिक्षे ध्यासते आसते इत्यासते वायुर्मा महादेभ्यः तेभ्यो रक्षतु गच्छेम सुकृतः सुकृतो वयं सुकृत इति सुकृतः वयमिति वयं यास्ते ते रात्रिः स्वितः स्वितर्देवयानी देवयानीरन्तरा देवयानीरिति देवायानी अन्तरा द्यावापृथिवी वयन्ती द्यावापृथिवी इति द्यावापृथिवी वियन्तीति वियन्ती गृहीश्चात् सर्वैः प्रजयानो प्रजयेति प्राजयान्वग्रे अग्रे स्वः सुवरुहानाः रुहानास्तरता रजागुंसै ये देवाः देवा यज्ञहनः यज्ञहनो यज्ञमुषः यज्ञहन इति यज्ञहनः यज्ञमुषो दिवि यज्ञमुष इति यज्ञामुषः दिव्यधि अध्यासते आसते इत्यासते सूर्यो मामादेभ्यः देभ्यो रक्षतु गच्छेम सुकृतः सुकृतो वयं सुकृत इति सुकृतः वयमिति वयं येनेन्द्राय समभरः पयागुंसे समभर इति समभरः पयागुस्त्युत्तमेन उत्तमेन हविषा उत्तमेनेत्युत्तमेन हविषा जातवेदः इति जातावेदः तेनाग्ने त्वमुता उत वर्धयेम यमको सजातानागुश्रेष्ठे सजातानामिति सा जातानां श्रेष्ठ्या आधिधेक्यनं येनमित्यनं यज्ञहनो वै यज्ञहन इति यज्ञहनः वै देवा यज्ञमुषः सन्ति यज्ञमुष इति यज्ञामुषः